अथर्ववेदीय शांति पाठ श्री गणेशाय नमः। ओम भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पक्षेमाक्षभीर्यजत्राः, स्थिरेरंगे सुष्टुवान् सुस्तनूभिः, विषेम देवहितं युधायुः। ओम स्वस्ति नो इंद्रो वृद्धशवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्ताक्षर्यो अरिष्टनेमि, स्वस्ति नो बृहस्पतिर्ददातु। ओम शांति शांति शांति। अथ गणपति अथर्वशीर्ष। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। ऋतं वचमि सत्यं वचमि, अवत्वं मा अववक्तारं, अवश्रोतारं, अवदातारं, अवधातारं, अवाञ्चानमवशिष्यम्, अवपश्चात्तात्, अवपुरुस्तात्, अवोत्तरातात्, अवदक्षिणातात्, अवोच्चोद्वारातात्, अवधारातात्, सर्वतो मां पाहि समन्तात्। त्वं वाङ्मयस्तवं चिन्मयः, त्वं आनन्दमयस्तवं ब्रह्मामय, त्वं सचिदानन्दादितियोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीदं तत्त्वो जायते, सर्वजगदीदं तत्त्वस्थिष्यति, सर्वजगदीदं त्वयि लयमिष्यति, सर्वजगदीदं त्वयि प्रत्येति। त्वं भूमिरापो अनलो अनिलो नमः, त्वं चत्वारिक वाक्पदानि, त्वं गुणत्रयातीत, त्वं अवस्थात्रयातीत, त्वं देहत्रयातीत, त्वं कालत्रयातीत, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मक, त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णुस्तवं, रुद्रस्तवं, इन्द्रस्तवं, अग्निस्तवं, वायुस्तवं, सूर्यस्तवं, चंद्रमास्तवं, ब्राह्मभूर्वस्वरों। गणादिपूर्वमुच्चार्यं वर्णादि तदनन्तरं, अनुस्वारः परतरः अर्धेन्दुलसितं, तारेण रुद्धं एतत्त्वमनुस्वरूपं, गकारः पूर्वरूपं, अकारो मध्यं रूपं, अनुस्वारश्चान्त्यरूपं, बिन्दुरुत्तरूपं, नाधसन्धानं, संहितां सन्धि, सेषां गणेश विद्या, गणकृषि, निच्छ्रुत गायत्री छंद, गणपतिर्देवता, ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्थहस्तं पाशं अंकुशधारिणं, रदं च वरदं, हस्तेर्विभ्राणं शकध्वजं, रक्तं लंबोदरं, शूर्पकर्णकं, रक्तवाससं, रक्तगन्धानुलिप्ताङ्ग, रक्तपुष्पैः सपूजितं, भक्तानुकंपिनं देव, जगत्कारणं अच्युतं, आविर्भूतं च सृष्टयादो प्रकृते पुरुषात्परम्। एवं ध्यायति यो नित्यं, स योगी योगिनां वर,
नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लंबोदराय कदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। एतत् अथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाधते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायं ध्यानो दिवसकृतं पापं नाशयति प्रातर्ध्यानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राध्यानोपविघ्नो भवति धर्मात् काममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं यो यदि मोहाद्दस्यति स पापीयान् भवति सहस्रवर्णात् यं यं कामधीते तं तमनेन साधेत अनेन गणपतिभिषिचितं स वाङ्मी भवति चतुर्थ्यामंशन जपति स विद्यावान् भवति इत्यर्थवर्णवाक्यं ब्रह्माध्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वाङ्कुरजति स वैष्णवो पमो भवति यो लाज्जेर्यजति सो यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छित फलमाप्नोति यः साज्जसमीरतिजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान् समय गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्नन्धो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति। य एव वेद इत्युपनिषद् अथर्ववेदीय गणपत्युपनिषद् समाप्ते। शांति पाठ ओम सहनावतु सहनो भुनक्तु सवीर्यं करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहे। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पक्षिमाक्षभीर्यजत्राः स्थिरेरङ्गे सुष्टुवांसस्तनूभिः विषेम देवहितं युधायुः। ॐ स्वस्ति नो इन्द्रो वृद्धशवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षर्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः।